अस्मिन् कार्यक्रमे मुख्य वक्ता रूपेण आगतः डॉक्टर उपेन्द्र भार्गवः महोदयः। महोदयः उज्जयिन्यां महर्षि पाणिनि संस्कृत एवं वैदिक विश्वविद्यालये सहायकः आचार्यः, विभागाध्यक्षः, विशेष कर्तव्यस्थ अधिकारी परीक्षा च वर्तते। महोदयः संस्कृत भारती विद्वत् परिषत् मालवा प्रान्तस्य संयोजकः अपि अस्ति। अस्य वयं सौभाग्यशालिनः यत् महोदयः अस्माकं कार्यक्रमे मुख्यवक्तारूपेण उपस्थितः अस्ति। महोदयस्य हार्दं स्वागतम्। अहं कार्यक्रमे आगताः सर्वेषां दर्शकानां, छात्राणां, वरिष्ठजनानाम् अपि स्वागतं करोमि। नमस्कारः। वस्तुतः भवतः सर्वान् श्रुत्वा अहं न केवलम् आनन्दितः अपि तु आश्चर्यचकितः अस्मि। सर्वाभिः भगिनीभिः यथा अस्माकं संस्कृतस्य कार्यं क्रियते तद् वस्तुतः नितराम् अभिनन्दनीयं वन्दनीयं च विद्यते। अत्र नास्ति मम काचित् विप्रतिपत्तिः अस्मिन् कथने। वस्तुतः किमस्ति, सर्वप्रथमं मया इदानीं किं वक्तव्यम् एतदपि अहं किञ्चित् चिन्तने एव कष्टम् अनुभवामि। मम कृते सूचना आसीत् यत् भवतीनां कार्यक्रमस्य अद्य समारोपः विद्यते, अतः तं समारोपम् अभिलक्ष्य मया किञ्चित् तत्र वक्तव्यम् अस्ति इत्येव। किन्तु अयं वस्तुतः न तु समारोपः, अयं तु साक्षात्, नाम अहं पश्यन् अस्मि, समारोपः तु नास्ति एव, अयं तु बीजारोपणं विद्यते संस्कृतकार्यस्य, संस्कृत उत्थानस्य। न केवलं बीजारोपणम् अपि तु अत्र संस्कृतकार्यस्य महान् कश्चन वृक्षः भवतीभिः स्थापितः विद्यते। तादृशस्य वृक्षस्य अहं साक्षात् स्वरूपस्य दर्शनम् इदानीं कृतवान्। भगिन्यः कथं तावत् अस्माकं राष्ट्रस्य राष्ट्राध्यक्षवर्यायाः जीवनचरित्रस्य चित्रणं कृतवत्यः, नितरां तत् वन्दनीयम्। साक्षात् केवलं द्वित्राः मिलित्वा एव तथा किमपि चिन्तयन्ति रचयन्ति एतत् शक्यमेव नास्ति। वस्तुतः तत्र सर्वाभिः मिलित्वा यथा परिश्रमः कृतः तस्य परिश्रमस्य अयं फलरूपेण अस्माभिः दर्शनं क्रियते। वस्तुतः भवत्यः अत्र भगिन्यः एव अधिकाः सन्ति इति कृत्वा अहं तत्र भगिनीभिः, तत्र ये न्यूनसङ्ख्याकाः भ्रातरः सन्ति तेषां कृतेपि इदानीं भवत्यः भवति इत्येव प्रयोगः मया करिष्यते इत्येव। यतोहि अहं गत अभिप्राये तत्र इन्नौरं गतवान् आसम् उपवेशनमध्ये। तदानीं चेतनमहोदयः उक्तवान्, महोदय तत्र अस्माभिः कार्यक्रमः चिन्तितः अस्ति, तस्य कार्यक्रमस्य समारोपः कल्पितः, तत्र भवान् आगच्छतु इति कृत्वा। अहम् अनुक्षणम् उक्तवान् भवतु अहम् आगमिष्यामि इति कृत्वा। किन्तु तत्र आगत्य मया किं वक्तव्यं वस्तुतः तदहं न तदानीं चिन्तितवान् आसम्, न इदानीं तु इदानीं मम चिन्तनमेव न आगच्छति। संस्कृतस्य तादृशं स्वरूपं मया दृष्टं यत् इदानीं मार्गदर्शनस्य आवश्यकता तु नास्ति। किं वा मार्गदर्शनं करवाणि इति अहं तु न वक्तुं प्रभवामि। तत्र मार्गदर्शनस्य अपेक्षा तु नास्ति, दर्शनस्य अपेक्षा विद्यते। यद् मया दृष्टं तदेव मया किञ्चित् विचार्यते। भवत्यः मध्ये मध्ये गीतानि अपि प्रस्तुतवत्यः। व्याकरणस्य उपरि तु अस्माभिः चिन्तनं न क्रियते एव, भाषायाः प्रगाढतायाः विषयेपि चिन्तनम् इदानीं नैव क्रियते एव। यतोहि तन्न अस्माकम् अभीप्सितम्। इदानीम् अस्माकम् अभीष्टं विद्यते संस्कृतभाषा भवतीनां सर्वासां मुखम् आगच्छतु इत्येव। वस्तुतः भाषा सा
इदानीं भवतीनां मुखे विद्यते। अवस्थायाः अपि तत्र चिन्ता नास्ति, अवस्थायाः अपि चिन्तनं नास्ति। यथा उच्यते खलु यत् वयः ये ज्ञानार्थं पिपासवः सन्ति तेषां कृते वयस्य समीक्षा नैव क्रियते। ये ज्ञानमिच्छन्ति तेभ्यः वयस्य समीक्षा नैव भवति। अतएव अस्माभिः तत् पठितमासीत्। पूर्वं यदा अध्ययनसमये वयम् अध्येतारः आस्म तदानीम् अस्माभिः तत्सर्वं किञ्चित् पठितमासीत्। ये ज्ञानपिपासवः सन्ति ते वयसः चिन्तां नैव कुर्वन्ति, तत्सर्वं विहाय ते केवलं ज्ञानार्जनं कुर्वन्ति। तदस्माभिः पठितम्। किन्तु इदानीं तत्सर्वं मया साक्षात् दृष्टम्। मातृकल्पानाम् अवस्थायाः विषये न वदामि, तासां वयसः विषये न वदामि, तासाम् उत्साहः कथम् आसीत्, तासां कथं प्रदर्शनम् आसीत्, तासां मुखे कीदृशी कान्तिः आसीत्, कियान् विश्वासः आसीत् संस्कृत संभाषणे। मया कदापि पूर्वम् एवं नैव दृष्टम्। समाजस्य इदं तादृशं कार्यं समाजे यथा प्रवर्तते वस्तुतः तत्तु समाजस्य कृते नितरां प्रेरणायै कल्पते। भवत्यः सर्वाः अपि अभिनन्द्याः, प्रणम्याः मातृदेवताः। सर्वाः अपि भगिन्यः प्रणम्याः मया। याः अस्माकं नाम अत्र कार्यकर्त्र्यः सन्ति ताभिः सर्वाभिः महत् कार्यं कृतमस्ति, महत् कार्यं सम्पादितमस्ति। यथा पूर्वम् अस्माकं ये च संस्कृतभारत्याः आरम्भसमये ऋषयः आसन्, आरम्भकर्तारः, तैः यथा चिन्तितं स्यात्, तैः यथा चिन्तितम् अभविष्यत् अथवा तैः यथा चिन्तितमस्ति तादृशं चित्रं जगति अवतारयितुं यत् प्रयत्नम् अस्माभिः चिन्तितमासीत् वस्तुतः तत् तादृशं चित्रं समाजे इदानीं प्रदर्श्यमानं दृश्यते। भव्यं तन्महदद्भुत दृश्यं कांक्षे वीक्षितमाशु इति अस्माकं गीतस्य महती पंक्तिरस्ति। इमां पंक्तिं स्मृत्वा स्मृत्वा गीत्वा गीत्वा एव वयं संस्कृत भवनस्य कश्चन चित्रं चिन्तयामः। तादृशं चिन्तनमिदम् इदानीं भवतीभिः भगिनीभिः अस्माकं कार्यकर्तृभिः तत्र याः नियोजिताः सन्ति ताभिः सर्वाभिः अपि सम्यक् रूपेण परिपालितमस्ति। अतः इदानीं मया किमपि अधिकं वक्तव्यं नास्ति, किमपि वक्तुम् अधिकं नास्ति। यद् भवतीभिः क्रियते वस्तुतः तत् सर्वाभिः यत् क्रियते तत् सर्वमपि समाजस्य कृते महत् चित्रम् उत्पादयति। इदमेव वस्तुतः संस्कृतस्य कार्यम्, इदमेव संस्कृतस्य समाजाय कार्यम्, इदमेव समाजस्य राष्ट्राय कार्यम्, इदमेव अस्माकं राष्ट्रस्य वास्तविकं स्वरूपम्। संस्कृतं तु अस्माकं मुखे भवत्, ग्रन्थेषु मास्तु, पूजायाः कक्षे मास्तु। अगर अग्रवर्तिका भवति खलु, धूपवर्तिका भवति खलु, धूपवर्तिकायाः विषयः संस्कृतं मास्तु। भगवद्गीता इदानीं श्लोकानाम् उच्चारणं यथा अहं श्रुतवान्, महदानन्दं। तादृशं शुद्धम् उच्चारणं न समाजे कुत्रापि दृश्यते। वर्गेस्मिन् अहं दृष्टवान्, तत्र जम्मू कश्मीरतः अपि जनाः नियोजिताः सन्ति, देहलीतः सन्ति, पुण्यपत्तन महाराष्ट्रतः, गुर्जर प्रान्ततः, सकलमपि भारतम् अत्र दृश्यते। बिहार प्रान्ततः अपि अहं दृष्टवान्। सकलमपि भारतं, लघु भारतं यद् उच्यते अस्माभिः तत् तादृशं लघु भारतम् इदानीं मया दृष्टं श्रुतमपि। उत्तमः प्रयत्नः, उत्तमः प्रयासः अस्माकं कार्यकर्तृभिः कृतः विद्यते। अभिनन्दनीयः प्रयत्नः। संस्कृतं केवलं ग्रन्थानां भाषा नास्ति, ग्रन्थानां भाषा तु अनन्तरम् अस्ति। पूर्वं तु भाषणस्य विषयः, चिन्तनस्य विषयः, अध्ययनस्य विषयः, अनन्तरं लेखनस्य विषयः। तर्हि लेखनं तु अन्ते कृतं स्यात् ऋषिभिः,
यत् इदं यत् ज्ञानं विद्यते तद् ज्ञानम् अग्रेसराणां कृतेपि भवतु इति विचिन्त्य तैः कुत्रचित् तत्सर्वं लिखितम् अन्ते। किन्तु पूर्वं तु गुरूणां मुखात् श्रुतं मध्ये अहं तत्र बहिर्गतवान् आसम् इत्यस्मात्। तर्हि अहं भाष्यमाणः आसम् यत् भवतीभिः यथा महता प्रयत्नेन सर्वासाम् अन्यासां भगिनीनां यथा प्रेरणा कार्यक्रमः कृतः अस्ति, वस्तुतः सः प्रेरणा कार्यक्रमः इदानीं समाजे सर्वतो कठिनः प्रयत्नः। यतोहि कश्चन एकः पूर्वं मध्ये एवं वातावरणम् आसीत् यत् संस्कृतस्य अध्ययनं किमर्थं, तर्हि संस्कृतस्य अध्ययनं किमर्थम् इत्यस्मिन् प्रसंगे केचन वदन्ति स्म अस्माकं ब्राह्मणानां भाषा इत्यस्मात् संस्कृतस्य अध्ययनं, मध्ये किञ्चित् परिवर्तनं जातं चेत् विषयः आगतः हिन्दूनां भाषा इत्यस्मात् संस्कृतस्य अध्ययनं, किञ्च इदानीं मध्ये आगतं यत् रोजगारमपि यत्र लभ्यते अतः संस्कृतस्य अध्ययनं। किन्तु इदानीं समाजे या चेतना आगता अस्ति सा चेतना वदन्ती अस्ति यदि विश्वस्य विषये किञ्चित् कल्याणम् इच्छन्ति, विश्वस्य विषये किञ्चित् ज्ञानम् इच्छन्ति, नाम मानवीयता अपि पुनः अन्तर्जालसमस्या अस्ति। विज्ञानविद् भवतु सोऽपि भाषते, संस्कृतस्य आवश्यकता अस्ति अस्माकं कृते, संस्कृतम् एव विज्ञानस्य प्रेरिका इति सोमनाथ महोदयः इसरो प्रमुखः अस्माकं विश्वविद्यालयस्य दीक्षान्त समारोहे एव समागतः आसीत् मुख्य अतिथिरूपेण। सः अत्रैव आगत्य संस्कृतस्य विषये 15 निमेषान् यावत् उक्तवान्। विज्ञान क्षेत्रे संस्कृतस्य किं महत्त्वम् इति कृत्वा सः भाषमाणः आसीत्। तेन यद् भाषितं तत्सर्वं सकलेऽपि विश्वे गतम्। सः उक्तवान् विज्ञानस्य मूलं वेदेषु विद्यते इति उक्तवान्। तर्हि ये विरोधिनः सन्ति ते बहुधा किमपि वृथा भाषणादिकं कृतवन्तः, किन्तु तत्पक्षेपि चर्चा प्रवृत्ता। तत्र सर्वत्र सोशल मीडिया इत्यादि क्षेत्रेषु सर्वैः पक्ष विपक्षयोः विषये बहुधा चिन्तनं कृतम्। अनेन समाजे कश्चन विषयः एवं प्रवृत्तः यत् संस्कृतस्य आवश्यकता विषये इसरो प्रमुखः अपि वदति, ISRO प्रमुखः अपि वदति, अनेन अस्य महत्त्वं निश्चयेन विद्यते एव। विज्ञानस्य इदानीं प्राध्यापकाः वा भवन्तु, विज्ञानस्य छात्राः वा भवन्तु, विज्ञानस्य ये तकनीकीविद् अपि सन्ति ते वा भवन्तु, सर्वैः अपि संस्कृतस्य महत्त्वम् अङ्गीक्रियते, अनुमन्यते, अनुपाल्यते। तदर्थं ते संस्कृतस्य अध्ययनं कुर्वन्तः सन्ति। DRDO मध्ये अस्माकं केचन परिचिताः सन्ति, सम्बन्धिनः अपि सन्ति, तेपि बहुधा तत्र तेषु विषयेषु चर्चां कुर्वन्ति। यथा दुर्गा सप्तशत्यां यथा भगवत्या युद्धं क्रियते दैत्यैः साकं, तर्हि युद्धं कुर्वती भगवती कान् अस्त्राणि कान् शस्त्राणि च प्रयुक्तवती, तेषां विषयेपि तेषां चिन्तनमस्ति। ततः प्रेरणादिकं स्वीकृत्य तेषां मनसि आगच्छति, ओहो एतादृशं शस्त्रमपि आसीत्, एतादृशम् अस्त्रमपि आसीत्, एवमपि प्रयोगः कृतः, भवतु नाम तर्हि एतस्य निर्माणं कथं शक्यते, अत्र का तकनीकीरस्ति यस्य प्रयोगं कृत्वा एतादृशानाम् अस्त्रशस्त्राणां निर्माणम् अस्माभिः कर्तुं शक्यते, तथा ते कुर्वन्तः सन्ति। सैनिकस्य शरीररक्षार्थं के नाम उपक्रमाः भवितुं शक्नुवन्ति, तेषां प्रेरणादिकं ते अस्माकं रामायणेषु रामायणयुद्धे यत् प्रवृत्तं तथा प्रेरणां स्वीकृत्य कुर्वन्ति। महाभारतयुद्धेषु यत् किमपि तत्र प्रयुक्तं तैः ततः स्वीकृत्य ते स्वीकुर्वन्ति, पुनः अन्यत्रापि स्वीकृत्य ते सर्वम् अस्माकं चिन्तनं कृत्वा एव सर्वत्र प्रवृत्ताः भवन्ति इति अस्माकं कृते महत् गौरवास्पदं विद्यते। अहम् इदानीं त्रिचतुर्दिनात् पूर्वं दृष्टवान्, कश्चन एकः भारतीयः एव युवानः आसीत्, सः तत्र रशिया देशं गतः स्यात्। रशिया देशे कश्चन वृद्ध इव जनः, वृद्ध इव नाम तस्य वयः 55 वा 60 यावत् स्यात्। सः क्वचित् किमपि अपपेय पदार्थं पीतवान् अपि आसीत्, तथा तस्य शरीरस्य भावेन दृश्यते स्म। अयं हिन्द नाम भारतीयः आसीत् युवा,
तेन साकं सः व्लॉगिंग कुर्वन् आसीत्, स्वकीयं वीडियो निर्माणं कुर्वन् आसीत्। वीडियो निर्माण समये एव सः पृष्टवान्, ओह ये देखो ये रसियन आ गया, अभी देखते हैं ये कुछ बोलता है। तो एवं सः उक्तवान्, तर्हि सः उक्तवान्, ए वेयर आर यू फ्रॉम? तर्हि सः उक्तवान्, इंडिया। इंडिया? हिंदुस्तान? हाँ, ओ संस्कृत संस्कृत। सः किंचित् पीतवान् आसीत्। सः अपि तेन पृच्छति, ओह संस्कृत संस्कृत, यू नो संस्कृत? तर्हि सः, हाँ संस्कृत संस्कृत, हाँ संस्कृत है, बोलो क्या है क्या है। तर्हि सः गणनाः तत्र वदति, द्वयस् त्रयस् एवं किमपि तत्र रसिया भाषायाः गणनाङ्काः ये सन्ति तेषां गणनाङ्कानां सः चर्चां तेन साकं करोति, किन्तु एषः मूर्खः किमपि संस्कृतं न जानाति। तर्हि एषः एवं कृत्वा तं सः दूरं प्रेरयति, यतोहि एषः संस्कृतं न जानाति, संस्कृतस्य शब्दान् न जानाति। सः संस्कृतस्य शब्दान् एनं वदति, तादृशः तत्र व्यवहारः, तेषां चिन्तनं तत्रापि संस्कृतस्य विषये विद्यते। अपरः एकः प्रसङ्गः विद्यते, यदा रूस् यूक्रेनयोर्मध्ये युद्धम् आरब्धम् अभवत्। अस्माकं भारतस्य काचित् महिला एव पत्रकार अस्ति तत्र आजतक मध्ये, श्वेता सिंह। सा तत्र यूक्रेन देशं गतवती। तत्र यूक्रेन देशे कश्चन सैनिकः तेन प्राप्तः, सः तस्य साक्षात्कारं कर्तुम् आरब्धवती। सा पृष्टवती, भवान् सैनिकः अस्ति, किमपि यत्र भयं भवति वा? सः उक्तवान्, आम् भयं भवति, यस् ऐ हैव फियर। तर्हि सः उक्तवान्, ओहो किमर्थं, कारणं किं? सा वदति, यतोहि अहं सैनिकः, अहं न तु क्षत्रियः इति उक्तवान् सः। ऐ एम् सोल्जर् बट ऐ एम् नॉट अ क्षत्रिय इति उक्तवान् सः। क्षत्रियः कः? बहु महान् प्रसङ्गः अस्ति एषः। आधुनिकतम युगे तत्र क्षत्रियत्वं जातिसूचकत्वं नास्ति एव। क्षत्रियत्व जाति विशेषः इति पदार्थः तत्र जातिर्नाम कास्ट सिस्टम इति नास्ति। रघुवंश महाकाव्ये कालिदासः वदति क्षत्रिय शब्दस्य विवृत्तिं, क्षतात् किलत्रायति इत्युदग्रः क्षत्रस्य शब्दो भुवनेषु रूढः, राज्येन किं तद् विपरीत वृत्ते प्राणौ रूप क्रोश मिलीम सर्वा। रघुवंश महाकाव्ये प्रसंगः विद्यते। राजा दिलीपः तस्य पत्नी द्वेपि मिलित्वा कामधेनोः पुत्री नंदिनी अस्ति तस्याः सेवनं कुर्वत्यौ स्तः। सा तयोः परीक्षां कृतवती नंदिनी। कश्चन सिंहः, माया सिंहः तेन उत्पादितः। सा सिंहः तस्य उपरि आक्रमणं करोति। सः शस्त्रान् उत्थापयति, शस्त्र संचालने अपि सः समर्थो न भवति। तर्हि सा वदति, भवान् मह्यं खादतु, एनां धेनुं गावं त्यजतु, सा तु मम माता इव। इदानीं भवान् मह्यं भुनक्तु, मम भोजनेन भवान् स्वकीयां बुभुक्षां नाशयतु इति वदति। तर्हि सः मायारूपी सिंहः वदति, भवान् तु मूर्खः इव भाति मत्कृते, यत् स्वल्पस्य हेतोर् बहु हातुमिच्छन् विचार मूढः प्रतिभासि मे त्वं। किञ्चित् स्वल्पम् अर्जयितुं बहु किमपि भवान् त्यक्तुमिच्छति, भवान् तु विचार मूढः इति। तर्हि सः वदति तत्र दिलीपः, क्षतात् किल त्रायति इत्युदग्रः। भवान् एवं जानातु, यस्य क्षतिः, यस्य नाशः, यस्य विनाशः जायमानः अस्ति, तस्य त्राणं रक्षणं यः करोति सः क्षत्रियः। तस्य मूल्यं नास्ति रक्षणस्य। स्वकीयान् प्राणान् अपि दत्त्वा यदि तस्य क्षयमानस्य पदार्थस्य, मनुष्यस्य, स्त्रियाः वा जीवस्य वा रक्षणं कर्तुं शक्नोति चेदपि तस्य रक्षणं करणम् एव तस्य महत् सौभाग्यस्य विषयो भवति। अतएव भगवद्गीतायां भगवतः कृष्णेन अर्जुनाय अपि उक्तं, हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम्, तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। भगवद्गीता तु युद्धस्य कृते सज्जतां कारयति, न तु नृत्यस्य सज्जतां कारयति। क्वचित् गत्वा हरे राम हरे कृष्ण इति नाम्ना नृत्यं वयं कुर्मः, तस्य सः भिन्नः विषयः। किन्तु वस्तुतः सः ग्रन्थः प्रेरणायाः ग्रन्थः। युद्धं नाम समाजे अस्माभिः कथं प्रवर्तितव्यं। यदि भवान् छात्रः अस्ति,
चेत् भवतां धर्म छात्र धर्म, अध्ययनमेव भवतां धर्म। भवान् यदि अध्यापकः चेत् अध्यापनमेव भवतां धर्मः। भवान् यदि तत्र धर्मगुरुः चेत् तत्र धर्मरक्षणत्वमेव भवतां धर्मः। भवान् वणिकः व्यापारी अस्ति चेत् व्यापार एव भवतां धर्मः। तादृशस्य स्वकीयस्य अनुष्ठानस्य, अनुष्ठानं नाम जीवने यत् अनुष्ठानं, या वृत्तिः अस्माभिः स्वीकृता सा वृत्तिरेव अस्माभिः पालनीया। तस्याः वृत्त्याः निमित्तं निरन्तरं यत् प्रेरयति शास्त्रं ग्रन्थश्च सः ग्रन्थः तच्छास्त्रं नाम भगवद्गीता। कारणं किं? सः स्वकीयां वृत्तिं परित्यज्य वदति, ओहो अत्र तु सर्वेपि मम मातुलाः सन्ति, मम परिचिताः सन्ति, मम परिजनाः एव सन्ति, एतान् कथं वा अहम् एतेषां मारणं करिष्यामि, कथं वा एतेषां हननं करिष्यामि, नाहं कर्तुं शक्ष्यामि, अहं तु अत्र रथस्य पृष्ठे उपविष्टः अस्मि, भवान् तु इतः बहिः चलतु। तर्हि किं वदति सः? किं भवान् स्वकीयां वृत्तिं परित्यज्य भवान् मोक्षं प्राप्स्यसि वा? न कदापि प्राप्तुं शक्ष्यति। हतो वा प्राप्स्यसि स्वर्गं। यदि भवान् युद्धं करोतु, युद्धं कुर्वाणः यदि भवान् अत्र मृत्युं प्राप्स्यति चेत् निश्चयेन स्वर्गं प्राप्स्यसि। युद्धेन यदि भवान् जितवान् तर्हि अवनीं प्राप्स्यति, सकलस्य भूम्याः भवान् नायको भविष्यति। अतः युद्धमेव इदानीं भवता कर्तव्यं, युद्धमेव भवतां धर्मः। इदानीं बारं सः तस्मै युद्धार्थमेव प्रेरयति। अयमेव धर्मः। स तु वदति यत् अहं तु एतत् सर्वं परित्यज्य भवतां नामादिकं स्वीकृत्य कुत्रापि वासं कर्तुं शक्ष्यामि, मम तु एकः ग्रामः मिलति चेदपि वरं, न मिलति चेदपि वरं, कुत्रापि गत्वा परिजनान् स्वीकृत्य गमिष्यामि, तत्रैव वासादिकं कल्पयिष्यामि, अत्र तु अहं न भवितुम् इच्छामि, किमर्थम् एतान् मारयामि इति कृत्वा। यदि इदानीम् एतादृशी स्थितिः अस्माकं समक्षे आगच्छति चेत् वयमपि किम् अर्जुनवत् आचरिष्यामः। ओ मास्तु मास्तु, कः युद्धं करिष्यति, किमर्थम् एतान् मारयामः, भवतु इतः अपि चलामः, वयं कुत्रापि अन्यत्र वासं परिकल्पयामः, अन्यत्र कुत्रचित् पर्वतेषु वन्यप्रदेशेषु वासं करिष्यामः, तत्र कल्पयिष्यामः, चलामः। तर्हि किं कृष्णः प्रसन्नो भविष्यति वा? ओहो तत्र गत्वा भवान् रामनाम संकीर्तनं, कृष्णनाम संकीर्तनं करिष्यति, ओहो उत्तमं कृतं, न भविष्यति। यतोहि स्वकीयान् भावान् सः भगवद्गीतायाम् उक्तवान् अस्ति। अतः तस्य तादृशानां भावानां रक्षणं, तेषां परिपालनं च अस्माभिः विधेयम् इति एतत् सर्वं विषयं कः वदति? भगवद्गीता। भगवद्गीता कस्यां भाषायां? संस्कृतभाषायाम्। अतः महत्त्वं कस्य? संस्कृतस्य महत्त्वं, भगवद्गीतायाः महत्त्वं, भाषायाः महत्त्वं, भाषायां निहितानां भावानामपि महत्त्वं विद्यते। अतः परस्परम् एकैकः अपि शब्दः एकस्याः भाषायाः सः तत्र तस्याः संस्कृतेः सूचको भवति। क्वचिदेकः शब्दः लभ्यते चेत् तेनैव एकेन शब्देन तस्य राष्ट्रस्य समग्रस्य संस्कृतेः परिचयः भवति इति एते विषयाः संस्कृतस्य इदानीम् आवश्यकता विषये समाजे चेतनां प्रसारयितुम् उपयोगिनः भवन्ति इति मे मतम्। इति कृत्वा एव मया एते विषयाः अत्र भवतीनां सर्वासामपि मातृशक्तीनां समक्षे प्रतिपादिताः। अत्र कश्चन शब्दः प्रवाहवशात्, वेगवशात्, मनोभाववशात् कुत्रचित् पृथक् भावान् जनयति चेत् तदर्थं क्षन्तव्योऽयं जनः। यदि किमपि अत्र प्रेरकम् अस्ति, अस्माकं समाजस्य कृते, भगिनीनां कृते उपयोगी भवति चेत् सः शब्दः, सः भावः मम गुरोः प्रदत्तः इति कृत्वा सः गृहीतव्या भवतीभिः। अन्यः यः च दुष्टविषयः मया कश्चन उक्तः स्यात् स्खलनेन वा सः क्षन्तव्यः इति उक्त्वा एव विरमामि। मम कृते अत्र अवसरं दत्तवद्भ्यः भवद्भ्यः सर्वेभ्यः आयोजकेभ्यः संस्कृतभारती परिवारस्य च कृते हार्दं हार्दं धन्यवादान् वितन्मि। बहु बहु धन्यवादाः। धन्यवादः महोदय। ये धन्यवादः ज्ञानम् महोदय। इच्छन्ति ते वयसा चिन्तां न कुर्वन्ति। विज्ञानस्य एषा भाषा अस्मान् सर्वान् एकत्रम् आनयति, जगति प्रसिद्धा अस्ति। भवान् धर्मस्य व्याख्या सम्यक् रूपेण उक्तवान्। धन्यवाद पुनश्च एकवारं। भवता मया भाषणेन वयं सर्वे प्रभाविताः, प्रोत्साहिताः, प्रेरिताः भवामः। वयं सर्वे सौभाग्यसम्पन्नाः स्मः यत् भवन्तं समवक्ता अस्मान् प्राप्तम्।
वक्ता दशसहस्रेषु इति उक्ति वयं सर्वे अनुभवामः। पुनश्च एकवारं धन्यवादः। वयं सर्वे मिलित्वा संस्कृतभाषायाः प्रचार प्रसारस्य कृते प्रयासं कुर्मः। अस्तु, वयं प्रथमवारम् अग्रे चलामः। एतावत् उत्कृष्टं संस्कृतं श्रुतवन्तः। आं महोदय, आम् धन्यवादः। आं महोदय। वयं सरलसंस्कृतमेव वदामः एव पठामः। इदानीम् एतावत् शुद्धम्, एतावत् उत्कृष्टं, कठिनं प्रथमवारं श्रुतवन्तः। आं महोदय, आं सत्यं खलु। धन्यवादः धन्यवादः। तत्र मया प्रयत्नः कृतः अधिकाः कठिनशब्दाः न भवेयुः इति कृत्वा पुनरपि इदानीं पर्यन्तम् अहं श्रुतवान् आसम् यत् भवान् संयोजकः अस्ति विद्वत्परिषदस्य, किन्तु इदानीं साक्षात् दृष्टवान् अपि। भवान् धन्यवादः। सत्यमेव विद्वान् अस्ति। औ इतः सर्वं भगवतः महाकालस्य भवतु। धन्यवाद महोदय।